श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 49 सर्गः। अथाङ्गदस्तदा सर्वान् वानरानिदमब्रवीत् परिश्रान्तो महाप्राज्ञः समाश्वास्य शनैर्वचः। वनानि गिरयो नद्यः दुर्गाणि गहनानि च दर्यो गिरिगुहाश्चैव विचिताः सर्वमन्ततः। तत्र तत्र सह अस्माभिः जानकी न च दृश्यते तथा रक्षोपहर्ता च सीतायाश्चैव दुष्कृती। कालश्च नो महान् यातः सुग्रीवश्चोग्रशासनः तस्माद्भवन्तः सहिताः विचिन्वन्तु समन्ततः। विहाय तन्द्रीं शोकञ्च निद्रां चैव समुत्थितां विचिनुध्वं तथा सीतां पश्यामो जनकात्मजाम्। अनिर्वेदं च दाक्ष्यं च मनसश्चापराजयं कार्यसिद्धिकराण्याहुः तस्मादेतद्ब्रवीम्यहम्। अद्यापीदं वनं दुर्गं विचिन्वन्तु वनौकसः खेदं त्यक्त्वा पुनः सर्वैः वनमेव विचीयताम्। अवश्यं कुर्वतां तस्य दृश्यते कर्मणः फलं परं निर्वेदमागम्य न हि नो मीलनं क्षमम्। सुग्रीवः क्रोधनो राजा तीक्ष्णदण्डश्च वानराः भेतव्यं तस्य सततं रामस्य च महात्मनः। हितार्थमेतदुक्तं वः क्रियतां यदि रोचते उच्यतां हि क्षमं यत्तत् सर्वेषामेव वानराः। अंगदस्य वच श्रुत्वा वचनं गन्धमादनः उवाचाव्यक्तया वाचा पिपासाश्रमखिन्नया। सदृशं खलु वो वाक्यम् अंगदो यदुवाचः हितं चैवानुकूलं च क्रियतामस्य भाषितम्। पुनर्मार्गामहे शैलान् कन्दरांश्च शिलास्तथा काननानि च शून्यानि गिरिप्रस्रवणानि च यथोद्दिष्टानि सर्वाणि सुग्रीवेण महात्मना विचिन्वन्तु वनं सर्वे गिरिदुर्गाणि संगताः। ततः समुत्थाय पुनः वानरास्ते महाबलाः विन्ध्यकाननसंकीर्णां विचेरुः दक्षिणां दिशम्। ते शारदाभ्रप्रतिमं श्रीमद्रजतपर्वतं शृङ्गवन्तं दरीवन्तम् अधिरुह्य च वानराः। तत्र लोध्रवनं रम्यं सप्तपर्णवनानि च विचिन्वन्तो हरिवराः सीतादर्शनकाङ्क्षिणः। तस्याग्रमधिरूढास्ते श्रान्ता विपुलविक्रमाः
न पश्यन्ति स्म वैदेहीं रामस्य महिषीं प्रियाम् ते तु दृष्टिगतं दृष्ट्वा तं शैलं बहुकन्दरम् अवारोहन्त हरयः वीक्षमाणाः समन्ततः अवरुह्य ततो भूमिं श्रान्ता विगतचेतसः स्थित्वा मुहूर्तं तत्राथ वृक्षमूलमुपाश्रिताः ते मुहूर्तं समाश्वस्ताः किञ्चिद्भग्नपरिश्रमाः पुनरेवोद्यताः कृत्स्नां मार्गितुं दक्षिणां दिशम् हनुमत्प्रमुखास्तावत् प्रस्थिताः प्लवगर्षभाः विन्ध्यमेवादितः कृत्वा विचेरुश्च समन्ततः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 49 सर्गः।